नमो नमः। अहं डाक्टर् प्रियङ्का सिन्हा मूलतः उत्तरप्रदेशस्य देवरिया जनपदतः अस्मि। मम उच्चशिक्षा काशीहिन्दूविश्वविद्यालयस्य संस्कृतविभागतः अभवत्। इदानीम् अहं केन्द्रीयसंस्कृतविश्वविद्यालयेन सञ्चालितं संस्कृताध्ययनकेन्द्रस्य शिक्षिकारूपेण कार्यं कुर्वती अस्मि। मया यः विषयः प्रस्तूयते तस्य शीर्षकः वर्तते संस्कृतकोशपद्धत्याः अन्तर्गते कोशानां प्रासङ्गिकता। संस्कृतं भारोपीयपरिवारस्य प्राचीनतमा अन्यतमा भाषारूपेण प्रसिद्धं लब्धम्। अस्याः भाषायाः अविच्छिन्ना धारा वैदिककालात् अद्यपर्यन्तं प्रभवति। भारतवर्षस्य अखिलं ज्ञानभण्डारं संस्कृतभाषायामेव अन्तर्निहितः वर्तते। अस्य ज्ञानभण्डारस्य अवगमनं शब्दशास्त्रेण विना भवितुं न शक्नोति। शब्दशास्त्रं किं? शब्दानां शास्त्रम् इति शब्दशास्त्रं। शब्दशास्त्रस्य द्वे अङ्गे स्तः व्याकरणं कोशश्च। एताभ्याम् अङ्गाभ्यां विना केषु शास्त्रेषु प्रवेशः भवितुं न अर्हति। एताभ्यां ज्ञानाभ्यां विना मनुष्याः अन्धः बधिरः सदृशाः सन्ति। एकस्मिन् स्थाने उक्तमपि अव्याकरणस्त्वन्धः बधिरः कोशविवर्जितः। अर्थात् ये व्याकरणं न जानन्ति, साधुशब्दः वा असाधुशब्दः इत्यस्य ज्ञानं नास्ति, ते अन्धसदृशः सन्ति। येषां बुद्ध्यां मस्तिष्के शब्दानां सङ्ग्रहः नास्ति, ते बधिरः सदृशः सन्ति। एतद् अतिरिच्य अष्टौ सङ्केतग्रहे अपि कोशशब्दस्य गणना वर्तते। यथा शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्याद् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः। प्रथमतः भारतैव शब्दानां सङ्ग्रहः कोशनिर्माणम् अभवत्। इयं परम्परा 600 वर्षं पूर्वस्यैव अस्ति। एवं प्रकारेण संस्कृतकोशपद्धत्याः प्रसारः अपि भारतैव जातः। संस्कृतकोशपद्धत्याः द्वे भेदे स्तः प्राचीनकोशपद्धतिः, आधुनिककोशपद्धतिः। प्राचीनकोशपद्धत्याः अन्तर्गते वैदिकाः लौकिककोशाः च आगच्छन्ति। सर्वप्रथमः प्रसिद्धः वैदिककोशः निघण्टुः अस्ति। अयं कोशः 3 काण्डेषु विभक्तः तथा प्रायः 1800 वैदिकशब्दानां सङ्ग्रहो विद्यते। यास्कस्य टीका निरुक्तम् अस्मिन् कोशे अस्ति। यः जगतः प्रथमः शब्दार्थकोशः एवं विश्वकोशः अस्ति। प्राचीनकोशपद्धत्याः अन्तर्गते अत्युत्तमः लौकिककोशः, समानान्तरकोशः वा थेसेरस् रूपेण प्रसिद्धः अमरकोशः एव। अयं कोशः 6ष्ठशताब्द्याम् अमरसिंहेन प्रणीतः। अमरसिंहस्य पूर्ववर्ती कोशकाराः प्याडिः, कात्यायनः, भागुरिः इत्यादयः कोशकाराः नामलिङ्गयोः उभयोः शैल्योः निर्देशः स्वस्वकोशे अकुर्वन्। परम् अल्पीयांशाः कोशकाराः नाम्ना एव निर्देशः स्वस्वकोशे अकुर्वन्। अन्यकोशकाराः लिङ्गानाम् उल्लेखः एव मुख्यो विषयो गृहीतवन्तः। परञ्च अमरकोशकारः नामलिङ्गयोः उभयोः शैल्योः निर्देशः करोति स्म। तथा स्वकोशस्य अभिधानं नामलिङ्गानुशासनम् इति कृतम्। इयं शैली अद्वितीया आसीत्। कोशकारः स्वपूर्ववर्ती अनेकानां कोशानाम् आश्रयं गृहीतवान्। यथा मेदिन्यमरमाला च, त्रिकाण्डोरत्तमालिका, रन्तिदेवभागुरश्च, ब्याडिः शब्दार्णवस्तथा, द्युरूपो कलिङ्गश्च, रभसः पुरुषोत्तमः, दुर्गाभिधानमाला च, संसारावर्त शाश्वतो, विश्वोपत्तालितश्चैव
वाचस्पतिः हलायुद्धौ हारावली शाहसाङ्को विक्रमादित्य एव च हेमचन्द्ररुद्रश्चाप्यमरोऽयं सनातनः। एतेषु कोशेषु अनेके कोशाः अमरकोशकालस्य समये विद्यमानाः आसन्। एतेषां कोशानां वैशिष्ट्यम् अमरकोशस्य प्रस्तावनाद्वारैव व्यक्तः। यम् अमरसिंहः स्व अमरकोशस्य मङ्गलाचरणानन्तरं प्रस्तुतं। यथा समाहृत्यानतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैः नामलिङ्गानुशासनम्। इत्यस्य कोशस्य अपरे नाम त्रिकाण्डम् अपि वर्तते। त्रिकाण्डस्य तात्पर्यं यस्मिन् त्रीणि काण्डानि सन्ति, यथा स्वर्गादिकाण्डं, भूम्यादिकाण्डं, सामान्यादिकाण्डम्। अस्मिन् कोशे प्रायः अनुष्टुप् छन्दे 1600 श्लोकाः सन्ति, तथा 20,000 शब्दाः। अस्य कोशस्य महता सदा अग्रसारितो भवति। अस्मिन् कोशे प्रायः 50 टीकाः प्रणीताः सन्ति, तथा विदेशी भाषासु अपि प्राप्ता। सुप्रसिद्धः टीकाकारः भानुजीदीक्षितः शब्दार्थयोः तादात्म्यम् अभाषितं कृत्वा अष्टाध्यायी अमरकोशस्य वैशिष्ट्यं प्रस्तुतं कृतवान्। यथा अष्टाध्यायी जगन्माता अमरकोशो जगत्पिता। एतस्य कोशस्य पश्चाद्वर्ती धनञ्जयः हलायुधस्य कोशकाराः अमरसिंहेन प्रभाविताः। भारते आधुनिकपद्धत्याः निर्मिताः शब्दकोशाः द्वयोः वर्गयोः स्थापयितुं शक्यन्ते। एतेषु एका धारा आसीत् यस्याम् आङ्ग्लभाषायाः, जर्मन् भाषायाः वा इत्यादिभिः भाषाभिः सह संस्कृतकोशाः निर्मीयन्ते स्म। अस्याः पद्धत्याः प्रवर्तकाः मूलनिर्मातारः वा संस्कृतविद्वांसः आसन्। अस्यां धारायाम् आधुनिकरीत्या शब्दकोशनिर्माणकार्यं भारते विदेशीयविद्वद्भिः, धार्मिकप्रचारकैः, सर्वकारीयप्रशासकैः च आरब्धम्। 1918 वर्षे डाक्टर् विल्सन् महोदयेन संस्कृत-आङ्ग्लशब्दकोशः निर्मितः। अस्य ग्रन्थस्य प्रस्तावना ज्ञायते यत् पुरातनव्यवस्थायाः केचन संस्कृतकोशाः तस्मिन् समये विद्यमानाः आसन्। कोलब्रुक् इत्यनेन अनुदितः अमरकोशः अपि उपस्थितः आसीत्। वस्तुतः विल्सन् महोदयस्य कोशं द्विभाषिकः पर्यायशब्दकोशः इति वक्तुं शक्यते। मोनियर् विलियम्स् इत्यस्य द्वौ शब्दकोशौ, संस्कृत इंग्लिश डिक्शनरी एंड इंग्लिश संस्कृत डिक्शनरी प्रसिद्धौ स्तः। अस्य प्रकाशनम् 1950 वर्षे जातम्। एतयोः अनन्तरम् आप्टे डिक्शनरी इति अत्युत्तमः कोशः वर्तते। आधुनिककोशकला आधारेण वामन शिवराम आप्टे महोदयः 1989 वर्षे ए प्रैक्टिकल संस्कृत इंग्लिश डिक्शनरी इति शब्दकोशस्य सङ्कलनं कृतवान्। तस्य महती प्रशंसा आसीत्। द्वितीयनवविधि अनुसारं नूतनप्रेरणाभिः सह संस्कृते एतादृशाः शब्दकोशाः निर्मिताः यस्य माध्यममपि संस्कृतम् आसीत्। एतेषु प्रकारेषु शब्दकोशेषु द्वौ शब्दकोशौ विशेषरूपेण उल्लेखनीयौ स्तः। प्रथमः शब्दकल्पद्रुमः, द्वितीयः वाचस्पतिः। शब्दकल्पद्रुमः अयं कोशः राजा राधाकान्तदेवेन विरचितः 5 खण्डेषु विभक्तः एकभाषीयः संस्कृतमहाकोशः अस्ति। 28
वर्षतः 8,50 अष्टादशशतं वर्षपर्यन्तं निर्माणकार्यं प्रचलति। अस्मिन् कोशे गृहीताः शब्दाः पदानि सन्ति तथा शब्दानां व्युत्पत्ति व्याख्या प्रमाणम् इत्यादयः विविधाः विषयाः आसन्। ऐतिहासिकदृष्ट्या भारतीयशब्दकोशानां विकासक्रमे अत्युत्तमः कोशः इति वक्तुं शक्यते। परवर्तिषु कोशेषु न अपितु भारतीयभाषायाः सर्वेषु कोशेषु अपि अस्य प्रभावः व्यापको अस्ति। वाचस्पत्यम् इति संस्कृतमहाकोशः तर्कवाचस्पति तारानाथ भट्टाचार्येण प्रणीतः। अस्य महाकोशस्य निर्माणकार्यं षड्षष्ट्याधिक-अष्टादशशततमे वर्षे प्रारब्धं तथा निर्मितस्वरूपम् 18 वर्षाद् अनन्तरं 84-अष्टादशशततमे वर्षे आगतम्। 48-19-शततमे वर्षे पुणे नगरे केन्द्रसर्वकारेण प्रदत्तवित्तीय अनुदानेन डॉक्टर S.M. कत्रे इत्यस्य निर्देशनेन बृहत् एन एन्साइक्लोपेडिक डिक्शनरी ऑफ संस्कृत ऑन हिस्टोरिकल प्रिंसिपल्स इति विशालः संस्कृतकोशः निर्मातुम् आरब्धः, यः पश्चात् अमृत माधव घाटगे इत्यस्य निर्देशने प्रगतः। 18-19-शततमे वर्षे प्रथमः भागः प्रकाशितः। प्रायः 50 विद्वांसः आसन्। ते विद्वांसः 1400 ग्रन्थानाम् अध्ययनं कृतवन्तः। 76 वर्षेभ्यः शब्दानां संग्रहः अनवरत चलति। केवल अकारैः वर्णैः अधुना 35 भागाः प्रकाशिताः। 20 लक्षं शब्दाः सन्ति। सर्वप्रथमः बृहद् विश्वकोशः रूपेण प्रसिद्धः। डॉक्टर कत्रे संस्कृतस्य अपि च आधुनिकभाषाशास्त्रस्य महान् विद्वान् आसीत्। अस्य कोशस्य शब्दानां संकलने, अर्थनिर्धारणे च संस्कृतविशेषज्ञानां तत्तद्विषयाणां प्रौढविद्वानानां च पूर्णसहायतां ग्रहीतुं प्रयत्नाः क्रियन्ते। आङ्ग्ल, जर्मन, फ्रेंच, रूसी इत्यादीनां भाषाणां सर्वेषां समृद्धानां संस्कृतशब्दकोशानां विशालाः सामग्रिः परीक्षितो अस्ति। अतः उपरोक्तशब्दकोशः अद्य पर्यन्तं सर्वेषु संस्कृत आङ्ग्लकोशेषु सर्वोत्तमः भविष्यति इति निश्चितम्। संस्कृतद्वारा अनेके लघु बृहत् संस्कृतशब्दकोशाः निर्मिताः, परं तेषां महत्त्वं शब्दकोशविकासस्य इतिहासे विचारयितुं न शक्यते। अनेके संस्कृतशब्दकोशाः निर्मिताः, येषु भारतीयभाषाणां माध्यमेन संस्कृतशब्दानाम् अर्थानां परिचयः भवति, न तु तेषु स्वतन्त्रं लक्षणं दृश्यते। यथा मराठी-संस्कृतकोशः, संस्कृत-हिन्दीकोशः, संस्कृत-तमिलकोशः, संस्कृत-तेलुगुकोशः, संस्कृत-गुजरातीकोशः इत्यादयः। संस्कृतकोशपद्धत्याः प्रासङ्गिकता वर्तमानयुगे अपि प्रत्येक क्षेत्रे दृश्यते, परम् आधुनिकपद्धतिमनुसृत्य कोशनिर्माणम् अधिकं भवति। यथा शब्दकल्पद्रुमः, वाचस्पत्यं, संस्कृत-आङ्ग्ल डिक्शनरी, इंग्लिश-संस्कृत डिक्शनरी इत्यादयः। यन्त्रारोपितकोशांशः इति वेबसाइट मध्ये शब्दकल्पद्रुमः, वाचस्पत्यम् इत्यादयः कोशाः सन्ति। वाचस्पत्यं, शब्दकल्पद्रुमः एतयोः कोशयोः डिजिटल्करणम् अपि अभवत्, अर्थात् कोलेन विश्वविद्यालयस्य वेबसाइट मध्ये। तथा PDF अपि अर्काइव मध्ये उपलब्धम् अस्ति। अमरकोशः, वाचस्पत्यम् एवं शब्दकल्पद्रुमः इति नाम्ना एंड्रॉयड ऐप अपि वर्तते। अस्य निर्माता सृजन झा तथा निदेशकः मदन मोहन झा महोदयः अस्ति। अतः शोधकार्ये तथा केषामपि ग्रन्थाध्ययने सहायतां कुर्वन्ति। कोशकार्यस्य निर्माणकार्येऽपि कोशानां प्रासङ्गिकता
वर्तते। वर्तमानकाले अनवरतकोशानां निर्माणकार्यं प्रचलति, अतः रोजगारः अपि प्राप्तं कर्तुं शक्नुवन्ति। यथा पुणे एकस्मिन् स्थाने एकः डेकन् महाविद्यालयः अस्ति, तत्र 6 सप्ततिवर्षेभ्यः बृहत् कोशस्य निर्माणं चलति। तर्हि ये कार्यं कुर्वन्ति ते धनमपि प्राप्नुवन्ति। एतद् अतिरिक्त कोशानां निर्माणं चलति, यथा धातुकोशः, सुबन्तकोशः, सुभाषितकोशः इत्यादयः। अतः शब्दकोशानाम् अध्ययनं करणीयं, यतोहि एतेषां प्रासङ्गिकता सर्वस्मिन् कालेषु अस्ति।